ओम श्री गुरुभ्यो नमः। श्री तोटकाष्टकम्। विधिता किल शास्त्रसुधा जलधे महितोपनिषत् घटितार्थनिधे। हृदये कलये विमलं शरणं भवशङ्करदेशिकमे शरणम्। करुणावरुणालय पालय मां भवसागरदुःखविदुनहृतं। रचया किल दर्शनतत्त्वविदं भवशङ्करदेशिकमे शरणम्। भवता जनता सुखिता भविता निजबोधविचारण चारुमते। कालयेश्वर जीव विवेकविदं भवशङ्करदेशिकमे शरणम्। भव एव भवानिधि मे नितरां समजायत चेतसि कौतुकिता। मम वारय मोहमहाजलधिं भवशङ्करदेशिकमे शरणम्। सुकृतेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता। अतिदीनमिमं परिपालय मां भवशङ्करदेशिकमे शरणम्। जगतीमवितुं कलिताकृतयो विचरन्ति महामहसश्चलतः। अहिमांशुरिवात्र विभासि गुरो भवशङ्करदेशिकमे शरणम्। गुरुपुङ्गवपुङ्गवकेतनते समदामयतां न हि कोऽपि सुधी। शरणागतवत्सलतत्त्वनिधे भवशङ्करदेशिकमे शरणम्। विदिता न मया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो। धृतमेव विधेहि कृपां सहजां भवशङ्करदेशिकमे शरणम्। भवशङ्करदेशिकमे शरणम्। भवशङ्करदेशिकमे शरणम्।